संस्कृताय नमो नमः। मम नाम रेणु झा, अंशकालिक सहायक प्राचार्य, नागा अर्जुन उमेश संस्कृत महाविद्यालय तरोनी दरभंगा। अहं तत्रैव शिक्षकोऽस्मि। तो वर्गः शास्त्री तृतीयखण्डस्य शीर्षकः कविकुलकमलदिवाकरस्य महाकविकालिदासस्य पूर्वमेघदूतस्य द्रष्टव्यः श्लोकस्य अहं सस्वरपाठं करोमि। कश्चित् कान्ताविरह गुरुणा स्वाधिकारात् प्रमत्तः सापेनास्तङ्गमितमहिमा वर्षभोग्येन भर्तु यक्षश्चक्रे जनकतनया स्नानपुण्योदकेषु स्निग्धछाया तरुषु वसतिं रामगिर्याश्रमेषु तस्मिन्नद्रौ कतिचिदेवला विप्रयुक्तः सकामे नीत्वा मासान् कनकवलय भ्रंसरिक्तप्रकोष्ठ अखाढस्य प्रथमदिवसे मेघमालिष्टसानुं वप्रक्रीडा परिणतगज प्रेक्षणीयं ददर्श जातं वंशे भुवनविदिते पुष्करावर्तकानां जानामि त्वां प्रकृतिपुरुषं कामरूपं मघोन तेनार्थी त्वं त्वयि विधिवशात् दूरबन्धुर्गतोऽहं याञ्चामोघावरमधिगुण नाथ मे लब्धकामा मन्दं मन्दं नुदति पवन सानुकूलो यथा त्वां वामाश्चायं नदति मधुरं चातकस्ते सगन्धः गर्भाधान क्षणपरिचयान् नूनमाबधमाला सेविष्यन्ते नयनसुभगं खेभवन्तं बलाका तां चावस्यं दिवसगणना तत्परामेकपत्ने मव्यापन्नामविहतगतिर्द्रक्ष्यसि भ्रातृजायाम् आशाबन्धः कुसुमसदृशं प्रायसो ह्यङ्गनानां सद्यः पाति प्रणये हृदयं विप्रयोगे रुणति आपृच्छस्व
पदे पदे रङ्केतं मेखलासो काले काले भवति भवतो यस्य संयोगमेत्य स्नेहाव्याप्तिश्चिरविरजं मुञ्चतो बाष्पमोस्रम् वक्रः पन्था यदपि भवतः प्रस्थितस्योत्तरासां शोधोत्सङ्गप्राणये विमुखो मास्ममूढोज्जयिन्या विद्युद्दामस्फुरितचकिते स्तत्रपराङ्गनानां लोलापाङ्गैर्यदि न रमसे लोचनैर्वञ्चितोऽसि विचिक्षोभस्तनितविहगा श्रेणिकाञ्ची गुणाया संसर्पन्त्या स्खलितसुभगं दर्शितावर्तनावे निर्विन्ध्याया पथि भवरसा भ्यन्तरसन्निपत्य स्त्रीणामाद्यं प्रणयवचनं बिभ्रमो हि प्रियेषु वेदितवन्तं ललितवनिता सेन्द्रचापं सचित्रा सङ्गीताय प्रहतमुरजा स्निग्धगम्भीरघोषम् अन्तस्तोऽयं मणिमयभुव स्तुङ्गमभृङ्लिहाग्रा प्रासादास्त्वां तुलयितुमलं यत्र तस्तैर्विशेषे संस्कृताय नमो नमः।